अथ दुर्गा द्वात्रिंशन्नाममाला दुर्गा दुर्गाति शमनी दुर्गा पद्मनिवारिणी दुर्गमच्छेदिनी दुर्गा साधिनी दुर्गनाशिनी दुर्गतोद्धारिणी दुर्गा निहन्त्री दुर्गमापः दुर्गमज्ञानदा दुर्गा दैत्यलोकदवानला दुर्गमा दुर्गमा लोका दुर्गमात्मस्वरूपिणी दुर्गमार्गप्रदा दुर्गा विद्या दुर्गमाश्रिता दुर्गमज्ञानसंस्थानं दुर्गमज्ञानभाषिणी दुर्गमोहा दुर्गमगा दुर्गमार्थस्वरूपिणी दुर्गमासुरसंहन्त्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमता दुर्गम्या दुर्गमेश्वरी दुर्गभीमा दुर्गभामा दुर्गभा दुर्गधारिणी नामावलिमिमां यस्तु दुर्गाया मम मानवः पठेत् सर्वभयान्मुक्तो भविष्यति न संशयो। ओम सर्वै वै देवां पुनस्तु काशित्वं महादेवी सा ब्रवीत अहं ब्रह्मस्वरूपिणी मत्तः प्रकृति पुरुषात्मनं जगत् शून्यं च अहमानन्दानानन्दौ अहं विज्ञानाद्विज्ञाने अहं ब्रह्मा ब्रह्मणि वेदितव्ये अहं पञ्चभूतानि अहमखिलं जगत् वेदोऽहं विद्याहं अजाहमनजाहम् अधश्च चोर्ध्वं च त्र्यक्षाहम् अहं रुद्रेभिर्वसुभिश्चरामि अहमादित्यैरुत विश्वदेवैः अहं मित्रावरुणाभ्वौ भर्मि अहम् इन्द्राग्नि अहम् अस्मिनाभ्वौ अहं सोमं त्वष्टारं पूषणं भगं ददामि अहं विष्णुमुरुकुल्मं ब्रह्माणं प्रजापतिं दधामि अहं ददामि द्रविडं हविष्मते प्राप्ये यजमानाय सुन्वते अहं राष्ट्री संगमनि वसूनां चिकितुषी प्रथमा यज्ञीयानाम् अहं सुवे पितरमस्य मूर्धन्मं यो निरप्स्वन्तः समुद्रे य एवं वेद सदैवीं सम्पदमाप्नोति ते देवा अब्रुवन् नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणताः स्मृतां ताम् अग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु इष्टां दुर्गां देवीं शरणं प्रपद्या महेश्वरान्नाश्रित्यै नमः देवीं वाचमजनयन्त देवास्तां विश्वरूपाः पशवो वदन्ति सा नो मन्देशमूर्जं दुहाना धेनुर्वागसमानुसुश्रुतेतु कालरात्रिं ब्रह्मसुतां वैष्णवीं स्कन्धमात्रं सरस्वतीमदितिं दक्षदुहितं नमामः पावनां शिवाम् महालक्ष्म्यै च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी प्रचोदयात् आदितिर्यजनिष्ठ दक्षिया दुहिता तव तां देवा अन्वजायन्त भद्रा अमृतबन्धवः कामो योनिः कमला वज्रपाणिर्गुहा सा मातरिश्वाभृङ्गः पुनर्गुहा सकला माया च उच्चैषा विश्वमाता दिविद्यो ऐषात्मशक्तिः ऐषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा ऐषा श्रीमहाद्या य एवं वेद शशोकं तरति नमस्तेऽस्तु भगवती मातरस्मान् पाहि सर्वतः सैषाष्टौ वसवः सैषैकादश रुद्राः सैषा द्वादशादित्याः सैषा विश्वे देवाः सोमपाश्च सैषाया प्रधाना असुरा रक्षांसि पिशाचा यक्षाः सिद्धाः सैषा सत्वरजसमांसि सैषा ब्रह्म विष्णु रुद्ररूपिणी सैषा प्रजापतिन्द्रमनभः सैषा ग्रह नक्षत्र ज्योतिषी कलाकाष्ठादिकालरूपिणी तामहं प्रणौमि नित्यं पापापहारिणीं देवीं मुक्तिमुक्तिं प्रदायिनीं अनन्तां विजयां शुद्धां शरण्यां शिवदां शिवां वियधिकार संयुक्तं वीतिहोत्र समन्वितं अर्धेन्दुलस्तं दिव्या बीजं सर्वार्थसाधकम् एवमेकाक्षरं ब्रह्म यतः शुद्धचैतसः ध्यायन्ति परमानन्दमया ज्ञानां पुराशयः वाङ्माया ब्रह्मसुस्तस्मात् षष्ठं वक्त्रसमन्वितं सूर्यो वामश्रोत्रबिन्दु संयुक्तष्टातृतीयः नारायणेन सम्मिश्रो वायुश्चादरुक्ततः वृक्षैर्निमाण पुण्यः च महदानन्ददायकः ऋतपुण्डरीकमध्यस्थां प्रातः सूर्यसमप्रभां पाशाङ्कुशधरां सौम्यां वरदाभयहस्तकां
त्रिनेत्रां रक्तवसनां भक्तकां दुघाम्बरे नमामि त्वां महादेवीं महाभयविनाशिनीं महादुर्गपशमनीं महाकारुण्यरूपिणीं यस्याः स्वरूपं ब्रह्मादयो न जानन्ति तस्माद्युच्यते अज्ञेया यस्या अन्तो न लभ्यते तस्माद्युच्यते अनन्ता यस्या लक्ष्यं नोपलक्ष्यते तस्माद्युच्यते अलक्षा यस्या जनं नोपलभ्यते तस्माद्युच्यते अजा एकैव सर्वत्र वर्तते तस्माद्युच्यते एका एकैव विश्वरूपिणी तस्माद्युच्यते अनेका अत एवोच्यते अज्ञेयान्ता लक्ष्या जैकानेकेति मंत्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्याः परतरं नास्ति सैषा दुर्गा प्रकृतिता तां दुर्गां दुर्गमां देवीं दुराचार विघातिनीं नमामि भवभीतोऽहं संसारार्णवतारिणीम् इदम् अथर्वशीर्षं योदिते स पञ्चाथर्वशीर्ष जपफलमाप्नोति इदम् अथर्वशीर्षमज्ञात्वा योर्चां स्थापयति शतलक्षं प्रजप्त्वापि सोर्चा सिद्धिं न विन्दति शतमष्टोत्तरं चास्य पुनश्चेत्या विधि स्मृतः दशवारं पठत्यस्तु सद्यः पापै प्रमुच्यते महादुर्गानि तरति महादेव्याः प्रसादतः सायमधियानो दिवसकृतं पापं नाशयति प्रातरधियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति निशीथे तुरीय संध्यायां जप्त्वा वाक्सिद्धिर्भवति नूतनायां प्रतिमायां जप्त्वा देवता सान्निध्यं भवति प्राणप्रतिष्ठायां जप्त्वा प्राणानां प्रतिष्ठा भवति भौमा शून्यां महादेवी सन्निधौ जप्त्वा महामृत्युं तरति स महामृत्युं तरति य एवं वेद इत्युपनिषत् ॐ अम्बे अम्बिकां बालिकेन मानयति कश्चन स सस्य सुखः सुपतिकां कां पीलवासिनीम्